आकारान्तः स्त्रीलिङ्गः अन्या शब्दः आकारान्तः स्त्रीलिङ्गः अन्या शब्दः अन्या अन्या अन्ये अन्ये अन्याः अन्याः हे अन्ये हे अन्ये हे अन्ये हे अन्ये हे अन्याः हे अन्याः अन्याम् अन्याम् अन्ये अन्ये अन्याः अन्याः अन्यया अन्यया अन्याभ्याम् अन्याभ्याम् अन्याभिः अन्याभिः अन्यस्यै अन्यस्यै अन्याभ्याम् अन्याभ्याम् अन्याभ्यः अन्याभ्यः अन्यस्याः अन्यस्याः अन्याभ्याम् अन्याभ्याम् अन्याभ्यः अन्याभ्यः अन्यस्याः अन्यस्याः अन्ययोः अन्ययोः अन्यासाम् अन्यासाम् अन्यस्याम् अन्यस्याम् अन्ययोः अन्ययोः अन्यासु अन्यासु अन्या अन्ये अन्याः अन्या अन्ये अन्याः अन्या अन्ये अन्याः हे अन्ये हे अन्ये हे अन्याः हे अन्ये हे अन्ये हे अन्याः हे अन्ये हे अन्ये हे अन्याः अन्याम् अन्ये अन्याः अन्याम् अन्ये अन्याः अन्याम् अन्ये अन्याः अन्यया अन्याभ्याम् अन्याभिः अन्यया अन्याभ्याम् अन्याभिः अन्यया अन्याभ्याम् अन्याभिः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु अन्यस्याम् अन्ययोः अन्यासु अन्यस्याम् अन्ययोः अन्यासु अन्या अन्ये अन्याः हे अन्ये हे अन्ये हे अन्याः अन्या अन्ये अन्याः हे अन्ये हे अन्ये हे अन्याः अन्या अन्ये अन्याः हे अन्ये हे अन्ये हे अन्याः अन्याम् अन्ये अन्याः अन्यया अन्याभ्याम् अन्याभिः अन्याम् अन्ये अन्याः अन्यया अन्याभ्याम् अन्याभिः अन्याम् अन्ये अन्याः अन्यया अन्याभ्याम् अन्याभिः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु अन्या अन्ये अन्याः हे अन्ये हे अन्ये
हे अन्याः अन्याम् अन्ये अन्याः अन्या अन्ये अन्याः हे अन्ये हे अन्ये हे अन्याः अन्याम् अन्ये अन्याः अन्या अन्ये अन्याः हे अन्ये हे अन्ये हे अन्याः अन्याम् अन्ये अन्याः अन्यया अन्याभ्याम् अन्याभिः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यया अन्याभ्याम् अन्याभिः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यया अन्याभ्याम् अन्याभिः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु आकारान्तः स्त्रीलिङ्गः अन्या शब्दः अन्या अन्ये अन्याः हे अन्ये हे अन्ये हे अन्याः अन्याम् अन्ये अन्याः अन्यया अन्याभ्याम् अन्याभिः अन्यस्यै अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्याभ्याम् अन्याभ्यः अन्यस्याः अन्ययोः अन्यासाम् अन्यस्याम् अन्ययोः अन्यासु